च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणश्च यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महत् संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे क्षीरञ्च मे वयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नाम जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च सुगञ्च मे शयनञ्च मे सोषा च मे सुदिनञ्च मे ॐ भगवते रुद्राय नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु तन्वने बाहुभ्यामुदते नमः यात इषः शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचागशीः गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गंशीः पुरुषं जगत् शिवेन वचसा त्वा गिरिसाक्षावदामसि यथा नस्तर्वमिद्यगतयक्ष्मगुं सुमना असत् अद्य वोचदधिभक्ताः प्रथमो दैव्योऽभिषग् अहीगुश्च सर्वान्त्यं भयं सर्वास्त्रयादु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः मङ्गलः मागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशाखुंहेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोज्याम् च ते हस्त इषवः पराता भगवो वप अवदत्य धनुस्त्वगुं सहस्राक्षशते शुधे निशीर्य तुल्यानां मुखा शिवो नः सुमना भव विद्यन्तनः कपर्दिनो विशल्यो बाणवागुं उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतिर्मे धृष्टमहस्ते बभूवते तनुः तयास्मान् विश्वतत्त्वमयक्ष्मया परिभुज नमस्ते अत्वायुधायानादताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिदे धन्वनो हेतिरस्मान् वृणक्तु विश्वतः इषुधिस्तवारे अस्मिन् निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः हिरण्यबाहवे नान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्मिञ्जनाय त्रिशीमतीनां पतये नमो नमो बभ्रुव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिरे पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिकृतायौषधीनां पतये नमो उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवेताय
यथा सत्त्वनां पतये नमः अयुनिव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रुताविभ्यो जिघागुसद्भ्यो मुष्णदां पतये नमो नमो शिवभ्यो पञ्चरभ्यः प्रग्रन्थानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च आतन्वानेभ्यः प्रचिदधानेभ्यश्च वो नमो नमः आयश्चभ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद् धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो इषुकृभ्यो धन्वकृभ्यश्च वो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च नमः ऊर्व्याय च वस्वन्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय नमो जघन्याय च बुद्धियाय च नमः स्वाभ्याय च प्रतिसर्याय च नमो याम्य क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय च शूराय चावभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमुखाय च नमो दूताय च प्रहिताय च नमो निसञ्जिनेषु धिमते च नमस्तीक्ष्णे च वेशायुधिने नमः स्वायुधाय च सुधन्वने नमः श्रुत्याय च पथ्याय च नमः काट्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्रियाय च तप्याय च नमो वात्याय च रेष्प्रियाय च नमो वास्तव्याय वास्तुपाय च
नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय नमः कीर्त्याय च कूल्याय च नमः पार्याय च भार्याय च चोत्तरणाय च नमः आचार्याय च आराध्याय च नमः षष्ठ्याय च फेन्याय च नमः सिगत्याय प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुरस्तये च नमो घोष्ट्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठ नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च सुष्ट्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च शूर्व्याय च नमः पर्णसद्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आक्षिदते च प्रक्षिदते नमो भक्तिरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मारोमु येषां किञ्चनाममत् या ते रुद्रशिवा तनूः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमशद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्तु धिक्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुरायजे पिता तदस्याम तव रुद्रप्रणीतौ महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वधीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अधिच देव ब्रोह्यधा जनः शर्म यच्छद्विपरुहा स्तुहि श्रुतं गर्तसदञ्जुवानं मृगन्न भीमोपहर्तृमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः रुद्रस्य हेतिर्वृणक्तु परित्वेटस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृडया मेढुष्टमशिवतमशिवो मनः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागैः विकिरदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् सहस्रयोजने वधं वाणि तन्मसि अस्मिन्महत्यर्नवेऽन्तरिक्षे भव अधि नीलग्रीवाश्चितिकण्ठाः सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठाधिपगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाशः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पतां पथिरक्षय ऐरवृधाय व्युधः ये तीर्थानि प्रचलन्ति सुधावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे
तेषागुं सहस्रयोजने वधन्वानि तन्मसि भ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राची दश दक्षिणा दश प्रदीचि दशोदीचिर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते विष्णो यश्च न द्वेष्टितं वोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु अमुष्टुहयस्वधन्वायो विश्वस्य क्षयति भेटजस्य यक्ष्वामहे सौ मनसाय रुद्रं नमो धर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः विश्वभेषजोऽयं शिवाभिमर्शनः एते सहस्रमयुतं पाशामृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरशिरुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति शान्ति शान्तिः ॐ अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे चित्तञ्च महाधीतञ्च वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मओजश्च मे सहश्च महायुश्च मे जराच आत्मा तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुज शरीराणि च मे ज्येष्ठ्यं च महाधिपत्यं च मे मन्यश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च महिमा च मे वरिमा च मे प्रधिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसिश्च मे विधिश्च मे क्रीडा च मे मोदः जातं च मे जनिष्यमाणं च मे सुभोक्तं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे क्षीरं लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं शोषा च मे सुदिनं च मे ऊर्च मे सुहृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सिद्धिश्च मे शपीदिश्च कृषिश्च मे वृष्टिश्च मे जयित्रं च म औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं पूर्णतरं च मे क्षुदिश्च मे कूयवाश्च मेऽन्नं च मे क्षुश्च मे व्रीहयश्च मे जवाश्च माशाश्च मे चिराश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मसुराश्च मे प्रियङ्गवश्च मेणवश्च मे श्यामाकाश्च मे दीवाराश्च मे
अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीतं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च म आपश्च मेरुधश्च म ओषधयश्च मे गिष्टपच्यं च मे गिष्टपच्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां व्यक्तं च मे वित्तिश्च भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसश्च मे रश्मिश्च मेधाभ्यश्च मे अधिपतिश्च म उपागुंसश्च मे अन्तर्यावश्च म ऐन्द्रवाजवश्च मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्था शुक्रश्च मे मन्थे च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म अग्रहाश्च मे दिग्रात्याश्च म ऐन्द्रा वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सारस्वतश्च मे भौष्णश्च मे पात्नीवतश्च मे हारियोजनश्च मे युग्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णयाश्च मे सुजश्च मे शमसाश्च मे ग्रावाणश्च मे श्वरवश्च म उपरवाश्च मे धिषुवने च मे द्रोणकलशश्च मे वायव्यानि पूतवृक्ष म आधवनीयश्च म आग्नेध्रं च मे हदिर्धानं च गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पतिताश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मेऽश्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे षट्परिरङ्गुलज्योतिषश्च मे यज्ञेन कल्पं वृक्ष मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे व्रतं च मे होरात्रयो वृष्ट्या बृहद्रथं धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे प्रियविश्च मे प्रियवी च मे जित्यवाच्च मे जित्यौही च मे पञ्चाविश्च पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे दुर्यवाच्च मे दुर्यौही च मे पष्टवाच्च पष्टौही च म उक्षा च मे वशा च मर्डभश्च मे वेहश्च मे नट्वान् धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतामात्मा यज्ञेन यज्ञो यज्ञेन कल्पताम् एका च मे त्रिस्रश्च मे पञ्च च मे सप्त च मे नव च एकादश च मे त्रयोदश च मे पञ्चदश सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे अष्टौ च मे द्वादश षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे भाजश्च प्रथमश्चाभिजश्च क्रतुश्च सुवश्च व्यष्टियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहुर्मनुर्यज्ञने बृहस्पतिरुक्थामदानि सगुंषि सद्विश्वे
सूक्तवाचः पृथिवीमा धर्मा माहिगुंशेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमतेन देवेभ्यो वाचमुद्यासः शुश्रूषेण्या मनुष्येभ्यस्तन्मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽज्यायागश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद् विराड जायत विराजो अधिपूरुषः अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्युं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतं वृषदाज्यम् पशोगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद् यदुस्तस्मादजायत तस्मादश्वा अजायन्त एकेचो भयादतः गावो हजिज्ञिरे तस्माज्जात अजावयः यत्पुरुषं व्यदधुः कथिधाव्यकल्पयन् मुखं किमस्य तौ बाहू रूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुरादिन्यः कृतः तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकानु अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रदिशश्च तस्रः विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भिः सम्भूतः पृथिव्यैरताच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रोपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतयः भवति
नान्यः पन्था विद्यते यनाय प्रतिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा अशन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः श्वदति दुर्गाणि विश्वानादेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरधितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वी भवातोकायतनया यशंयोः विश्वानिनो दुर्गः जातवेदः सिन्धुन्ननावादुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यवित्तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुंहुवेम परमा सधस्तात् तनः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोशिखमेढ्यो अध्वरेडु सनाच्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णो मागस्य पृष्ठमभिसंवसानो वैष्णवीं लोकह्यमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ मित्रस्यं वरुणः छिन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवत् तद्वक्तारमवत् अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीन्माम् आवेद्वक्तारम् ॐ शान्तिः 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 भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पत् नमर्षिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृत मन्त्रपतयः परा दुर्मामृषीं मन्त्रकृतो मन्त्रपतिं परादां वैश्वदे वाचमुद्यासको शिवामतस्थान् जुष्टां देवेभ्यः शर्म मेद्यौ शर्म पृथिवी
विश्वमिदं जगत् शर्म चन्द्रस्य सूर्यस्य शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्माहमिदमुपस्तरणं मे प्रजायै पशून् भूयादुपस्तरणमहं प्रजायै पशून् भूयासं प्राणापानौ मृत्योर्मापातं प्राणापानौ मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यास शुश्रूषेण्यां मनुष्येभ्यस्तन्मा देवा अवन्तु शोभा पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः